you all. Let you all open all your three eyes and manifest the powers of Mahasadashiva. Om नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। नंदेश्वर परमशिव समारंभां नित्यानंदेश्वरी पराशक्ति मध्यमाम् अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां। ललाटे त्रिपुंड्री निटिलकृतकस्तूरी तिलकः स्फुरन्मालाधार स्फुरितकटिकौपीनवसनः दधानो दुस्तारं शिरसि वनिराजं शशिकलां प्रदीपः सर्वेषाम् अरुणगिरि योगी विजयते। त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम्। ॐ श्री महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनाम् अवित्र्यवदो सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। अथ प्रथमचरित्रम्। अस्य प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथमचरितजपे विनियोगः। ध्यानं खड्गं चक्रगदेषु चापपरिघान् शूलं भुषुण्डीं शिरः शङ्खं सन्ददतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां यामस्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ओम नमश्चण्डिकायै। ओम मे मार्कण्डेय उवाच सावर्णे सूर्यतनयो यो मनुःकथितेष्टमः निशामये तदुत्पत्तिं विस्तरागततो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णेस्तनयो रवेः स्वारोतिषेन्द्रे पूर्वं चैत्रवंशसमुद्भवः सुरतो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजापुत्राणि बहुरसान् बभूवुश्शत्रभो भूप कोलाविध्वंसनस्तदा तस्य तैरमवद्युद्धम् आदिप्रबलदण्डिनः नूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागः सैस्तदा प्रबलार्मिः अमातैर्बलिभिर्दुष्टैः दुर्बलस्य दुरात्मभिः कोपबलं चापकृतं तत्रापि स्वपुरे सतः ततो मृगया व्याजेन हृदस्वाम्यस्य भूपतिः एकाकी हैमारुह्य जगामगहनं वनं स तत्राश्रममद्राक्षीत् द्विजवर्यस्य मेधसः प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थो कञ्चित्सकालं च मुनिना तेन सत्कृतः इतस्तेजस्य पितरं तस्मिन् मुनिवराश्रमे सोचिन्तयत् तदा तत्र मम त्वाकृष्टचैतनः मत्पूर्वैपालितं पूर्वं मया हीरम्पुरं हिदते मद्भृतैः धर्मतः पाल्यतेन वा न जाने स प्रधानो मे शूरसस्ति सदा मदः मम वैरिवशं यतः कान् भोगानुपलप्स्यते एवमानुगता नित्यं प्रसादनभोजनैः अनुवृत्तिं दुर्वन्तेद्य कुर्वन्त्यन्त्यमहीवृतम् असम्यगव्यशीलैस्तैः कुर्वद्भिः सततं विजं सञ्चितसोऽतिदुःखेन क्षयं घोषो गमिष्यति यदचान्यान्यसततं चिन्तयामास पार्थिवः तत्र विभ्राशमाभ्यासे वैश्यमेकं ददर्शतः सपृष्टस्तेन खस्तम्भो हेतुस्सा गमनयत्रकः सशोकैव कस्मार्थं दुर्मना इव लक्ष्यसे इत्याकर्ण्यावतस्तस्य भूपते प्रणियोदितं प्रत्युवाच संविष्यः प्रश्रयावनतो नृपं वैश्य उवाच समाधिर्नाम वैशोऽहम् उत्पन्नो दलिनां कुले पुत्रधारेण रसश्च
धनलोभादिसाधुभिः विहीनस्य धनेधारे पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरस्तस्ताब्दबन्धुभिः सोऽहं न वेत्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वधनानां च धाराणां चात्र संस्थितः किन्नु तेषां गृहे क्षेमम् अक्षेमं किन्नु सामृतं कथं न किन्नु सद्वृत्ता दुर्वृत्ता किन्न मे सुता राजोवाच एन्यरस्तो भवान् लुब्धैः पुत्रदाराभिर्जनैः तेषु कम्बोधस्नेहम् अनुवर्तनादिमानसं वैश्योवाच एवमेतत् यदा प्राह भवान् अस्मद्गतं वचः किं करोमि न वर्त्नाति मम निश्चरतां मनः हे सन्ध्यापितृस्नेहं धनलब्धे निराकृतः पदसदनहार्जं च हादितेष्वेव मे मनः किमेतन्नाभिजानामि जानं न विमहामते यप्रेमप्रवणं चित्तं द्विगुणेष्वबन्धुषु कृतां निशे मे निःश्वासो दूर्मनस्यं च जायते करोमि किं यन्न मनः तेषु प्रीतिषु निश्चरं मार्केण्डेयोवाच सदसौ सहितो विप्र तमुनिं समस्थितो समाधिर्नाम वैश्यासो सतपातिवसत्तमः कृत्वा ततो यदाज्ञायं यदाहं तेन संविदम् उपविष्टो काश्चित् चक्रदुर्विषपार्थिवौ राजोवाच भगवन् स्वामहं पृष्टुः मिच्छामि एकं वदश्वत् दुःखाय यन्मे मनसा स्वदित्यायन्ततां विना मम तगतराज्यस्य राज्याङ्गेष्वाखिलेष्वपि जानतोऽपि यदाज्ञस्य किमे सन्मुनिसत्तमः अयं च कृतपुत्रै दारैभिर्ते तदोचितः स्वदनेन शक्यन्तो तेषु हादितापति एवमेषदहं च जाप्याद्यद्वन्द्विदुःखितो दृशदोषपि विषये मम त्वा कृष्णमाणसो तत्किमेतन्महाभागः हेङ्मोहो ज्ञानिनोरपि ममास्थितभवत्येष विवेकान्धस्य मूढता श्रुवाच ज्ञानमस्य समस्तस्य जन्तोर्विषयगोचरे विषयश्च महभागः याति दैवं पृथक् पृथक् दिवान्धा प्राणिना केचित् गादा बन्धा सदा परे केचिद्विदा तथा रात्रः सदृशः ज्ञानिनो मनुजा सत्यं किन्तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्या तदोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गान् चावतन्धुषु कनमोक्षादृतान्मोहात् पीड्यमाणानभिक्षुदा मनुष्यमाणजव्याग्र साभिलासादुसतां प्रति लोभात् प्रत्युपकाराय अन्वेतान् किं न पश्यसि तदापि मम तावर्ते मोहगर्ते निपातिता महामाया प्रभावेन संसारस्थितिकारिणा तन्नातर्विस्मयकार्यः योगनिद्रा जगत्पतेः महामाया हरे सैषा तया सम्मोहिते जगते ज्ञानिनामभिजेतंसि देवी भगवती हि सा वरदाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेजतरातरं सैषा प्रसन्ना वरदा ननां भवति मुक्तये सा विद्या परमामुक्तिः हेतुभूता सनातनी संसारबन्धहेतुश्च सर्वेश्वरेश्वरी राजोवाच भगवन् कालिका देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्म्यास्याश्च किं सुजा यप्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्त्वा ब्रह्मविदामर श्रीवाच नित्येव सा जगन्मूर्तिः तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तालोके सान्निध्याप्यवधीयते योगनिद्रामिदा विष्णुः सगत्येकार्णविगिते आस्तीर्यशेषम् अभजत् कल्पान्ते भगवान् प्रभुः तथा द्वासुरो घोरौ विख्यातौ मधुकेलभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्दितौ सनाभिकमले विष्णुः श्रुतो ब्रह्मा प्रजापतिः विश्वातावसुरोचोग्रौ प्रसुप्तं च सनातनं दुष्टयोगनिद्रान्ताम् एकाग्रहृदये स्थितः विभोधनार्थाय हरे हरिनेत्रतालयां विश्वेश्वरीं जगद्धात्रीं श्रीसंहारकारिणीं निद्रां भगवतीं विष्णुः अतुलं तेजसः प्रभुः कारस्वरात्मिका सुधा तमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अधमात्रा स्थिता नित्यः यानुचार्य विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयि तद्धार्यते विश्वं त्वयि तत्सृजते जगते त्वयि तत्पाल्यते देवी त्वमत्यञ्चित सर्वदा वसृष्टरूपातं स्वरूपवाचपालने ता संहृति रूपाञ्चे जगतोऽस्ति जगन्मजे महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिः मोहरात्रिश्च दारुणा त्वं श्री त्वं ईश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा
तुष्टिः त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्किनी चापनी बाण वसुण्ठी परिगायुधा सौम्या सौम्यतराशेष सौम्येभ्यस्वति सुन्दरी पराट् पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं सूयसे तदा तया त्वया सृष्टा सगत्पात्याद्यो जगते स्वप्निद्रां शाम्नितः विष्णुशरीरगणम् अहम् ईशाने एव च कालिदासे यदोदस्त्वां कस्तोतं शक्तिमान् भवेत् सा त्वमित्वं प्रभावै स्वै हृदारे देव संस्कृता मोह एतौ दुरादर्शः वसुरो मधुकेलः प्रबोधं च जगत्स्वामिः नियतामच्युतो लघु बोधश्चक्रे तामस्य हन्तमेतो महासुरो विशुर्वाच एवं सुधा तदा देवी तामसी तत्र वेदसा विष्णोः प्रबोधनात् निहन्तो मधुगिरभो नेत्रास्य नासिका बाहुः हृदयेभ्यस्ततोरसः निर्गमे दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः हुतस्थौ जगन्नाथः तथा मुक्तजनार्दनः एकारवेः शयन ददृशादृशे च तौ मधुगिरभो दुरात्माना मतिवीर्यपराक्रमो क्रोधरक्षेक्षणावतं ब्रह्माण्डं जनिदोद्यमो सुमताय सदाभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभो तावप्यतिबलोन्मत्तो महामाया विमोहितो उक्तवन्तो वरस्मतो वर्यतामिति केशवम् श्रीभगवानुवाच भवेद्यामत्यमे दष्टौ मम वध्य उभावपि किमन्येन वरेणार्थ यदा वृत्तिं वृतं मया ऋषिर्वाच वञ्चिताभ्यामिति सदा सर्वमापोमयं जगते लोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहिन यत्रोर्वि सलिलेन बलिप्रदा ऋषिर्वाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण विच्छिन्ने जगनेशऋषीतयोः एवमेषा समुद्ब्रह्मण ब्रह्मणा संसदा स्वयं प्रभावमस्य देव्यासु भूय शृण्वतामि ते ऐं ॐ जयदेशमार्कण्डपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये प्रथमोऽध्यायः ॐ ऐं जयन्ती साङ्गायै सायुधायै सशक्तिकायै सपरिवारायै सवाहनायै ऐं बीजादिष्टात्रे महाकालिकायै नमस्कारान् समर्पयामि नमः। अथ मध्यमचरित्रम् अस्य मध्यमचरित्रस्य विष्णुऋषिः उष्णिक्छन्दः महालक्ष्मीदेवता शाकम्भरीशक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहाकालप्रीत्यर्थे मध्यमचरित्रतपे विनियोगः ध्यानम् अक्षरसिक्वरशं गदेषु गुलिशं पद्मं दनकुण्डिकां दण्डं शक्तिमसं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च ददतीं हस्ते प्रसन्नाननां सेवे सैरिभमर्दिनीं महः लक्ष्मीं सरोजस्थिता। ओं नमश्चण्डिकाजी ओं ह्रीं ऋषिराज देवासुरमभूद्युद्धं पूर्णमप्तशतं पुरा महिषे सुराणाम् अधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यै देवसैन्यं पराजितं जित्वा च सकला देवान् इन्द्रो भून्महिषासुरः ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गदास्तत्र यतुरेषगरुद्वजौ यदा वृन्दस्मन् महिषासुरदेशतं तद् सा कथयामातुः देवाभिविस्तरं सूर्येन्द्राग्निनिलेन्दुना यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृता सर्वे तेन देवाङ्गना भुवि विचरन्ति यथामत्या महिषेण दुरात्मना एतत् कथितं सर्वम् अमरार्विदेशितं शरणं व प्रपन्नास्मो वधस्तस्य विचिन्तितां नित्यं निशम्य देवानां मचांसि मधुसूदनः सकारगोपं शम्भुश्च भृगुटिकुटिलाननो ततोऽधिकोपात् पूर्णस्य चकिनो वदनात्ततः निश्चक्राममहत्येजा ब्रह्मणा शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरितः निर्गतं स्वमहत्येजः तच्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तम् इव पर्वतं ददृशस्ते सुरास्तत्र ज्वालाव्याप्यादिगन्तरम् अदुलं तत्र दत्तेज सर्वदेव शरीरजम् एकस्तं तत् भवन्नारी व्याप्तलोकत्रयानुषा यदवोचां समं तेजः तेन यामेन ता भवन् केशा बाहवो विष्णुदेशः सौम्येन स्तनयो रुक्मं मध्यं तेन ता भवते वसूनां च कराङ्गुल्यः कौबेरनिहसनासिका तस्या सुदन्ता सम्भूता प्राजापत्येन नयन्त्रिजं दिग्ने तथा पावकदेश ब्रोचसन्धियोश्चेदः श्रवणावनिनस्य च अन्येषां चैव देवानां शम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजो राशिसभोद्भवान् तां विलोक्यमतं प्रापरो अमरामिषार्थः शूलं शूलादिनिष्केष्य ददौ तस्यै पिनाकदृक् चक्रं च दत्त्वां कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणशक्तिं ददौ तस्य हृदासनः
तदो तस्ते सहस्राक्षो घंटाम ऐरावदा गजात कालदंडाति मोदंडम पाशं च अम्बुपतिर्ददो प्रजापतिस्ता क्षमालां तदो ब्रह्मा कमंडलम समस्त रोम कूपेश नदरश्मीन् दिवाकरः कालश्च तत्त्वं खड्गं तस्यास्तन्मदनिर्मलं क्षीरोदस्तामलम्मारमदरे तदाम्बरे चूडामणि तदा दिव्यं कुण्डले कनकानि च अर्धतन्त्रं तदा शुभ्रं केयूरान् सर्वबाहुषु नूपरो विमलो तद्वग्रैवेयकनमोत्तमम् अंगुलीयकरत्नानि समस्तान् स्वाङ्गुलीषु च विश्वकर्मा ददौ तस्य परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं ददंशनम् आम्लानपङ्कजां मालां शिरस्योरसिजापरम् अदजलधिस्तस्य पङ्कजं चातिशोभनम् हिमावन्वाहनं सिंहं रत्नानि विविधानि च तदा विशून्यं स्वरया पाणभात्रं धनादिभः शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारं ततो तस्यै दत्ते यपृथिवीमिमाम् अन्यैरपि सुरे देवी भूषणैरायुधैस्तथा समानीताननादोते सातः सम्मुहुर्मुहुर् तस्यानादेन घोरेण कृत्समां पूरितं नवः अमायतादिमहता प्रतिशब्दो महानभूत् चक्षुः सकलालोका समुद्रश्चकाम्बरी चचालवसुधातेः सकलास्तमयीधराः जयति देवा समुदा तामोचस्तिमवाहिनीं तुष्टोर्वणेश्चैनां भरक्तिनम्रात्ममूर्तिभिः सैन्यस्ते समुद्धस्तरतायुधाः आकिमेदविक्रोधदाभाष्य महिषासुरः अभ्यतावतां देवीम् अशेषैरसुरैर्वृतः सतदर्शततो देवीं व्याप्तिलोकत्रिषान्दुषः पादाक्रान्त्या न तपुपं किरीटो लिखिताम्बरां शोभिताशेषभातानां जनज्वानिस्वनेन तां निशोपुतहस्तेन समन्तात् व्याप्य संस्थितं ततः प्रवृतो युद्धं तया देव्या सदृशं शस्त्रास्त्रैर्बहुधा मुक्तैरादिपीडादिगन्धरं महिषासुरसेनानि चिक्षुराख्यो महासुरः युद्धस्तामरस्तान्ये चतुरङ्गबलान्विताः हतानामयुधषड्भिरुदाग्राख्यो महासुरः अयुध्यतायुधानां च सहस्रेण महाहनुः पञ्चाषड्भिश्च नियुतैरसिलो महासुरः अयुधानां च देषड्भिर्भाष्कलो युधेरणे गतवादिसहस्रोगैरनेकैः परिवारितः हृदोरथानां कोट्या च युद्धे तस्मिन् न युध्यत विडालाख्यायुधानां च पञ्चाषड्भिश्चरतायुधैः युधुस्तम्मुखे तत्र रथानां परिवारितः अन्ये च तत्रायुधशो रथनागः कोटिकोटिसहस्रेषु रथानां दन्तिनां ततः हयानां च वृतो यते तत्राभुर्महिषासुरः तोमरैबिन्दिपाले च शक्तिवरमुसले तदा केचित् चिक्षुभुशक्ति केचित् पाशां सदा परे देवीं खड्गप्रहारेषु तेन्द्रं हन्तं पृथक् सापि देवी च शस्त्राण्यस्त्राणि चण्डिका नीलयैव प्रसिद्धेद नदशस्त्रार्ष्णवस्तिनी आयस्थाना देवी स्तूयमानसुरेषभिः मुमोतासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि कृतोऽद्भुतसदो देव्यावाहनकेसरी शरासुरसैन्येषे वनेष्वभूतासनः युधातेति बिन्दिपालाशिपट्टशैः नाशयन्तोऽसुरगणान् देवी शक्योपवृन्दः अवादयन्त मनः गणा शङ्खास्तदा परे प्रजङ्गास्तु दीवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गतया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो नितकानमहासुरान् पातयामास चैवान्यान् घण्टासुन विमोहितान् असुरान् भूविभाषेण बद्ध्वा तान्यान्यकर्षयते केचित् विदाकृतास्तीक्ष्णे खड्गपाते सदा परे विपोदितानि पातेन गतया भुविषेरते वेमशकेचित् रुजलं मुसलेन प्रशंहतः केचिन्नपतिता भूमो भिन्ना शूलेन वक्षसि निरन्तरा शरोगेण कृता केतलित्रनाचरे सेनानुकारिणान् प्राणामोचस्त्रिदशार्दनः केषां शिब्बाः छिन्नग्रीवासदा परे श्रीरां शिपेतुरन्येषामन्ये मध्ये विदार्ताः विजनदङ्घा त्वपरे पेतुरव्यमहासुराः एकबाह्वाक्षिचरणा केचित् देव्या कृताः चिन्नेऽपि चान्ये शिरसि पतिता पुनरुद्धृताः कबन्धायुधुर्देव्या गृहीतपरमायुधाः नृतुस्ताप्तरे तत्ते युद्धे तोलयतार्षिताः कबन्धाश्चिन्नशिरसः खड्गशक्तिष्टिपाणयः दृष्टेति भाषन्तो देवी मन्ये महासुरः पातिरेतन आकाशवै असुरः सवसुन्दर आगम्य सा भवत्यत्र यत्र भूत् समाहरणः शोणितोगे महानद्यः सद्यस्तत्र प्रदृष्टभुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यम् असुराणां ददाम्बिका निनेक्षयं दावर्ण्यस्त्रधारमहासयं सदसिंहो मानादमत्रदान् दुदकेसरः शरीरेभ्यो मारारीणाम् असुनीव विजिन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यतेषां दुष्टोर्देव्या पुरुषो श्रीमतो देवी ॐ जयते मार्कण्डे पुराणे सावर्णिके वन्वन्तरे देवी माहात्म्ये द्वितीयोऽध्यायः ॐ क्लीं जयन्ती साङ्गायै सायुधायै सशक्तिकायै सपरिवारायै सवाहनायै
श्री महालक्ष्मी अष्टाविंशतिवर्णात्मिकायै लक्ष्मी बीजादिष्टात्रे नमस्कारान् समर्पयामि नमः। अथ तृतीयोऽध्यायः महिषासुरवधः। ध्यानम् उद्यद्भानुसहस्रकान्तिमरुणक्षोमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरं हस्ताब्जैर्धगतीं त्रिनेत्रविलसक्वक्त्रारविन्दश्रियं देवीं बद्धहिमां च रत्नमुकुटां वन्दे रविन्दस्थिताम्। ओं नमः चण्डिकायै। ओं ऋषिराज निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः सेनानि चिक्षुरकोपाययो योधुमताम्बिकां सदेवीं सरवर्षेण ववर्ष समरे सुरः यदा मेरुगिरे सिंहं तोयवर्षेण तोयितः तस्य चित्वा ततो देवीं नीलयैव शरोत्करान् जिघाणदुर्गान् बाणैर्यन्तारं चयुवाजिनां चिच्चेदं चाति समुद्रितं गात्रेषु चिन्नधन्वानमाशुकैः सचिन्नधन्वा विरतो हताश्वहतसारथिः अभ्यधावतदां देवीं खड्गधर्मसरोत्सरः सिंहमाहात्म्यखड्गेन तीक्ष्णधारेण मूर्धनि आजगानबुधे सव्ये देवीमप्यतिवेगवान् तस्या खड्गोबुधं प्राप्य पपालनृपनन्दन ततो जग्रह शुक्लं स गोपादरुणलोचनः चिक्षेपत तत्तु भद्रकाल्यं महासुरः जाज्वल्यमानं तेजोभिरभिमाम्राट् दृष्ट्वा तदा तपश्चूलं देवी शूलममुञ्चत तेन च दानीतं शूलं च स महासुरः हते तस्मै महावीर्ये मुहुर्मुष्यसमोत हूंकारभिहिता भूमो पातयामास निष्प्रभां भग्नां शक्तिं निबदितं दृष्ट्वा क्रोधसमन्वितः चिक्षेपतामरशूलं बाणे सदभिसाञ्चनते ततः समुत्पाद्य गदकुम्भान्तरस्थितः बाहुयुधे नियुधे तेनोते स्त्रिदिशारिणा युध्यमानो तु तस्मान्नागमहीं गतौ युधादेति सम्भृद्भिर्दारुणैः सवेगाकमुत्पाद्य निबध्य चमकारिणा करप्रहारेण सामस्यपदकृतम् उदग्रस्तने देव्या शीलवृक्षादिभिर्हतः दन्तमुष्णिकलैश्चैव करालस्य निपातितः देवी कृता कदा पाते चूर्ण्यमासदोदितं भाष्कलं भिन्दिबालेन भाने ताम्रं तदान्तकम् उग्रस्य मुग्रवीर्यं च दैवाचमहाहुणम्। क्षयम् एवं संक्षीयमाणे च स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामासताङ्गनान् काञ्चित्तुण्डप्रहारेण कुरुक्षेपे स्थितापरान् लाङ्गूलताडितान् साम्यान् शृङ्गाभ्यां च विदारितान् वेगेन काञ्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् बाधयामास भूतले निपात्य प्रमदादिकम् अभ्युधावतसोत्तरः सिंहः हन्तु महादेव्या कोपं चक्रे ततोऽम्बिका कुरक्षुन्नमहीतलाः शृङ्गाभ्यां पर्वतान्नुच्य दिक्षेपननाद च एकभ्रमणविक्षुन्न महितस्य विशीर्यत लाङ्ग्लेन हदस्ताब्दिः प्लावयामास सर्वतः धृतसिंहविभिन्नश्च खण्डं खण्डं योर्गनाः स्वतानिनासा सततो निसपेतुर्भसोत्तरः यदि क्रोधसमात्मातम् आपतन्तं महासुरं निःश्वासासन्निकं गोपा तद्वदायताकृत् साकृतस्य विपाशं तम्बवन्तमहासुरं तत्यातमाहिषं रूपं सोऽपि बब्धो महावृते ततस्य मोहवतस्य यावतस्य अम्बिकाशिरः तिनेतावत्पुरुषः खड्गपाणिरदृशयः देविचितेसायकैः तं खड्गचर्मणा तं ततः स्वभून्महागतः कर्षतस्तु करं देवीं खड्गेन निरगन्तत ततो महासुरो भूयो माहिषं विपुरस्थितः त्रैलोक्यसदातरं सदकृता जगन्माता चण्डिकापानमोत्तमं पापपुनपुनः नोत्रः ननुदलितादरसोऽपि मलवीर्यमदोदतः विषाणाभ्यां च दिक्षेप चण्डिकां प्रतिभूतरान् सा च तान् परिदांश्चेन चूर्णयन्ति शरत्करैः उवाच तान्मतोधूतमुखरागाकुलाक्षरं देव्युवाच गर्ज गर्ज क्षणमूढः मधु यावप्रियामयं मया त्वया हतिस्त्रेव गर्ज सन्ध्यासु देवताः ततः सोऽपि पराक्रान्त्या तदनुगा तदा आदिनिष्क्रान्ति एवासि देव्या वीर्येण संवृतः आदिनिष्क्रान्ति एवासो युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः ततो हाहा कृतं सर्वं दैत्यसैन्यं न नाशयत् प्रहर्षं च वरं जग्मुः सकला देवतागणाः तुष्टुष्टां सरां देवीं सह देवै महेशभिः सप्तरोगणाः ओम् ओम जय जय मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये तृतीयोऽध्यायः। ओम क्लीं ओम
साधिदाजे शक्तिगाये च परिवाराय च वाहनाये लक्ष्मी बीजाधिष्ठात्रे नमस्कारान् समर्पयामि नमः। अथ चतुर्थोऽध्यायः अपराजितस्तुतिः ध्यानं कालाप्रभाङ्कटाक्षैर अर्गुलवयदां मौलिबद्धेन्दुरेकां शङ्खं चक्रं कृपाणं त्रिशिखमुखरे रुद्धहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढं त्रिभुवनमखिलं तेजसा पूरयन्तीं नये दुर्गां व्याख्यां त्रिधपरिवृतां सेवितां सिद्धिकामैः। ओम नमः चंडिकाजी। ओम ऋषिर्वाच शक्रादय सुरगणानि वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तान्दुष्टपुरपणशरोधरां सा वाग्विप्रहर्षपुलकोत्कमचारुदेहाः देव्या जयातनं जगदात्मशक्त्या निशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यं भक्त्यानतास्मविददानुशुभानिधानः यस्या प्रभावमतुलं भगवान् अनन्तः ब्रह्मा हरस्तविघ्नबलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु नाशे स्वयं सुकृतीनां भवनेषु लक्ष्मी पापात्मनां कृतधियां ह्रेयबुद्धिः श्रद्धा सतं कुलजनप्रभवस्य लज्जा तां तां नतास्म परिपालय देवी विश्वं किं वर्णयाम तव रूपमचिन्त्य मेटते किञ्चातिवीर्य असुरक्षयकारि हारिभूरि किञ्चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुस्तमस्तजगतां त्रिगुणेऽपि दोषैः अज्ञायसे हरिहराधिभिरप्यपार किलमिदं जगद्वंशभूतम् अव्याकृताखि परमा प्रकृतिस्त्वमाद्य समुदीरणेन तृप्तिं प्रयान्ति स सकलेशमखेश देवी स्वाहा शिवैरिपुगणस्य तिरुः उच्चार्यसे एवमेतजने स्वदा च यामोक्तिहेतरभिचिन्त्य महाव्रतात्वम् अभ्यास्यसे तुण्यसिन्ध्य तत्त्वसारैः मोक्षादिभिर्मुनिभिरस्तसमस्तदोषैः विद्याहि सा भगवती परमा हि देवी श्रद्धात्मिका सुविमलर्घ्यदुषां निदानम् उद्गीतरम्यपवाटवतान्तसाम्नां देवी त्रयी भगवती भवभावनाय वार्ताति सर्वगतगतां परमाद्यहन्त्री सागरनोरसङ्घा श्रीकैटभारिहृदयैकगदादिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सः सममलं परिपूर्णचन्द्र बिम्बाणुकायिकनगोत्तमकान्तिकान्तम् अद्भुतं मातवृतं तथापि वक्त्रं विलोक्य सहिता महिषासुरेण विज्ञाननेव धनदैव यदस्तमेतं नीतं बलं सुविपुलं महिषासुरस्य ते सम्पन्ना जनपदेषु धनानि तेषां यशाञ्चिनत सीदति धर्मवर्गः धन्या स एव हृदात्मच भृत्यदारा येषां सदाभ्युभविदा भूति प्रसन्ना धर्म्याणि देवी सकलानि सदैव कर्मान् नित्यादृति प्रतिदिनं सुकृती करोति स्वर्गं प्रयान्ति ततो भवति प्रसादात् लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेषदन्तः स्वत्ते स्मृतामतिमतीव शुधानुदासि दारिद्र्यहारिणिका त्वधन्या सर्वोपकारकरणाय सदा दर्शिता एभिर्हदे जगदुपैति सुखं ददैते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममत्यमधिगम्य दिवं प्रयातो मत्वेदिनो न मनिहितान् विनिहन्ति देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वान् सुरानरीषु यत्प्रीणोषि शस्त्रम् लोकान् प्रयान्ति रिपुवोऽपि हि शस्त्रभूता इत्थं मतिर्भवति तेष्वपि तेऽपि साध्वी खड्गप्रभानिरकरैः विस्फुरणैस्तोग्रैः शूलाग्रकान्तिनिरहेण त्रिशोऽसुराणां यन्नागता बलयमां शमदन्तु गण्डम् योग्याननां तविलोकयतां तदेतते दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैता विचिन्त्यमतुल्यमन्यैः वीर्यं च हन्त्रिहृतदेव पराक्रमाणां वैरीष्वपि प्रकृतयदयातयेतम् केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकारिति हारिगुत्र चित्रे कृपा समररुषा तया दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोकमेतदखिलं नृपनाशनेन त्रातं त्वया समरमूर्धनि हेत्वा नीतादिवं नृपुगणा भयमभ्यपास्तम् अस्माकमुन्मत्तसुरारिभवं नमस्ते
शूलेन पाहितो देवी पाहि खड्गेन चाम्बिके घंटा स्वनेन चापद्यानि स्वनेन च प्राच्यां रक्षपतीत्यां च चण्डिके रक्ष दक्षिणे भ्रमणेनात्मषोडस्य उत्तरस्यां तदेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये वितरन्ति ते यानि चात्यत्य घोराणि तैरस्माक्ष्मा सदा भुवं खड्गशूलगदादीनि यानि सहस्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वशः ऋषिर्वाच एवं सुदासुरे देवी कुसुमे नन्दनोद्भवीः अच्युतां जगदां धात्रीं कदा गन्धानलेपनैः भक्त्या समस्ते सुदशे देवी धूपे सुधूपिता प्राह प्रसादसमुखीं समस्तान् प्रणतां सुरान् देव्युवाच प्रियतां तदुषः सर्वे यतस्मत्त्वभिवाञ्छितां देवा उदुः भगवत्या कृतं सर्वं न किञ्चित् विशिष्यते यतयं निहतशत्रुरस्माकं महिषासुरः यदि वापि मरोदेया त्वयास्माकं महेश्वरी संस्मृता तं नो हिंसेता परमापदः यस्तमत्यस्त्ववीरेभिः सांसोच्यत्यमलानने तस्या वित्तिर्विभवैः जनदारादिसम्पदाम् वृद्धये यस्मत्प्रसन्नातं भविता सर्वदाम्बिके ॐ इति प्रसादिता देवी जगता ते तदात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हितान्नृप इत्येतत्कथितं भूप सम्भूता सागिता पुरा देवी देवशरीरेभ्यो जगत्रयहुतैषिणी पुनश्च गौरी देहाता समभूता यदा भवते वधाय दुष्टदैत्यानां शुम्भजोः रक्षाणाय च लोकानां देवानामुपकारिणी तच्छृणुस्त्वमयाख्यातं यथावत्कथयामि ते ह्रीं ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये चतुर्थोऽध्यायः। ओम ह्रीं जयंती सांगायी सायुधायी सशक्तिकायी सवाहनाजी श्री महालक्ष्मी अष्टाविंशतिवर्णात्मिकाजी लक्ष्मी बीजायुष्टात्रे नमस्कारान् समर्पयामि नमः।
Shivoham. Om Nityananda Paramashivoham. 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 Om
Shivoham. Om Nityananda Paramashivoham. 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 Om
अथ पंचमोऽध्यायः देवी दूतसंवादः। अथ उत्तरचरित्रम्। अस्य उत्तरचरित्रस्य रुद्र ऋषिः अनुष्टुप्छन्दः महासरस्वती देवता भीमा शक्तिः भ्रामरी बीजं सूर्यसत्त्वं सामवेदस्वरूपं श्री महासरस्वती प्रीत्यर्थे उत्तरचरित्रजपे विनियोगः। ध्यानं घण्टाशूलहराणि शङ्खमुसले चक्रं धनुस्सायकम् हस्ताब्जैर्दधतीं घनान्तविलसते शीतांशुतुल्यप्रभाम् गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां पूर्वामत्र सरस्वती मनोभजे शुम्भादिदैत्यार्दिनीम्। ओम नमश्चण्डिकायै। ओम क्लीं ऋषिर्वाच पुराशुभ्यां सजीपतेः त्रैलोक्यं यज्ञभागश्च हृता मदबलाश्रयात् तावेव सूर्यतां तद्वत् अधिकारां तथैन्दवम् कौबेरमथयां यं च चक्राते वरुणस्य च तावेव पवतां चक्रधुर्वह्निकर्म च ततो देवा विनिर्दूता भ्रष्टराज्या पराजिताः हृदाधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवी संस्मरन्त्यपराजिताम् तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षण परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रदुष्टुवुः देवा वधुः नमो देव्ये महादेव्ये शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियतां प्रणतास्मता रौद्रायै नमो नित्यायै गौर्यै धात्रे नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्धे सिद्धे कूर्मो नमो नमः नैऋत्ये भूभृता लक्ष्मी शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यायै रौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता
नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाकुलेषु या भूतेषु सततं देव्ये व्याप्तिदेवी नमो नमः चितिरूपेण या कृत्स्नेतव्याप्या स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरैर्पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा न शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः या साम्प्रतं चोददैत्यपीतिरैः अस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तक्षणमेव हन्ति नः न सर्वपादो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याजयोतो ये जाह्नव्या नृपनन्दन सा ब्रवीतान् सुरान् सुभ्रुः भवद्भिस्तूयतेऽत्र का शरीरकोशाद्यथास्य समुद्भूता भ्रवीक्षिवा स्तोत्रं ममैतत् क्रियते शुम्भदैत्ये निराकृतः देवी समेते समरे निशुम्भेन पराजितैः शरीरकोशाद्यथास्य पार्वत्या निसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णाभूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं गतसचण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भाय साख्याता सातीव सुमनोहरा काप्यास्ते श्रीमहाराज भासयन्ति हिमाचलं नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यातं चासुरेश्वरः स्त्रीरत्नादिचारभङ्गी द्योतयन्ती सदृशा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हसि यानि रत्नानि मनयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भ्रान्तिते गृहे ऐरावत समानीतः गजरत्नं पुरन्दरात् पारिजाततरुच्छायन् तथैवोच्चैश्रवाहयः विमानं हंससंयुक्तम् एतत्तिष्ठति तेङ्गणे रत्नभूतासिनीतं यथासीद्वेषसोद्भुतं निधिरेष महापद्मः समानीतो धनेश्वरात् किञ्जल्कीनितदोताभिः मालामाम्लानपङ्कजां छत्रं ते वार्णङ्गेः काञ्चनस्रावि तिष्ठति तथा यं स्यान्दनवरो यः पुरासि प्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरीशा तु या हृता पाशशरीरराजस्य भ्रातुस्तव परिग्रहे ऋषुम्भस्याब्धिजातस्य समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यम् अग्निशोते च वाससि एवं दैत्येन्द्ररत्नानि समस्ताञ्चाहृतानि ते स्त्रीरत्नमेष कल्याणि त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वदः शुम्भः सतता चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्य यथा कार्यं त्वया लघो स तत्र गत्वा यत्रास्ते शैलोदेशेति शोभने सा देवीं तां तदप्राह लक्ष्मणं मधुरया गिरा दूत उवाच देवी दैत्येश्वरः शुम्भः त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशामहीगतः अव्याहताज्ञा सर्वासु यस्य सा देवयोनिषु निर्जिताखिलदैत्यारि स यदाह शृणुष्वदते मम त्रैलोक्यमखिलम् मम देवावशानुगाः यज्ञभागानहं सर्वम् अनुपश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनम् क्षीरोदमथनोद्भूतम् अश्वरत्नं मम अमरैः उच्चैश्रवससंज्ञं तत् प्रणिपत्य समर्पितम् नान्यानि देवेषु
गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां तां देवी लोके मन्ये महे वयं स्वात्वामस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भं मुरविक्रमं भज त्वं चञ्चलापाङ्गी रत्नभूतासि वय्यतः परमैश्वर्यमतुलं प्राप्स्यते मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा येदन्दार्यते जगते देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपतिः शुम्भः निशुम्भश्चापि तादृशः किं तत्र यत्प्रतिज्ञातं मिथ्या क्रियते गतं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति सङ्ग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र नृशुम्भो वा महाबलः मां जित्वा किञ्चिरेणात्र पाणिं गृह्णातु मे लघु दूतौवाच अभिलिप्तासि मयिवं त्वं देवी ब्रूहि ममाकृतः त्रैलोके कः पुमांस्तिष्ठे दग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवान् वयुधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका इन्द्राद्या सकला तेषां संयुगे शुम्भादीनां कथं तेषां श्रीप्रजास्यास्य सम्मुखं सा त्वं गच्छ मजीवोक्तं पार्श्वं शुम्भनिशुम्भयोः केशाकर्षणदुर्दूता गौरवामागमिष्यति देव्युवाच एवमेतत्पलिः शुम्भो निशुम्भश्चादिवीर्यवान् किं करोमि प्रतिज्ञामे यतनालोचिता पुरा सत्त्वं गच्छ मयोक्तं ते यदेतत् सर्वमादृतः तदा चक्ष्वासुरेन्द्राय तदयुक्तं करोतु यते ॐ जय जय श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये पञ्चमोऽध्यायः ओम क्लीं जयंती सांगाजी सायुधाजे सशक्तिकाजी सपरिवाराजी सवाहनाजी धूम्राक्षी विष्णुमायाजी चतुर्विंशदेवताभ्यो नमस्कारान् समर्पयामि नमः। अथ षष्ठोऽध्यायः धूम्रलोचनवधः ध्यानम् ॐ नागाधीश्वरविष्टरां पणिपनोत्तं सौररत्नावली भास्वद्देहरतां दिवाकरणिभां नेत्रत्रयोद्भासितां माला कुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्गनिलयां पद्मावती चिन्तये। ॐ ऋषिर्वाच इत्याकर्ण्यवचो देव्या सदतमर्षभूरितः समाजष्टसमागम्य दैत्यराजाय विस्तरात् तस्य तोदस्य तद्वाक्यम् आकर्ण्यात् सुररात् प्रतः सक्रोधप्राह दैत्यानाम् अधिपं धूम्रलोचनम् हे धूम्रलोचनाशु त्वं
तामानबलात् दुष्टां केशाकर्षणविह्वलां तत्परित्राणदः कश्चित् यदि वोत्तिष्ठते परः स हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेन त्यातशतः शीघ्रं सदैत्यधूम्रलोचनः कृतषष्ट्यसहस्राणाम् असुराणां धृतं जजो ते दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोचे प्रयाहीति मूलं शुम्भयोः न चेत् प्रीत्यादि भवति मन्भर्तारमुपैषिति ततो बलान्नयाम्येद्य केशाकर्षणविह्वलं देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहं। ऋषिरुवाच इत्युक्तस्योभ्यधावत्तो मसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म साचकारां विघातत अत क्रुद्धं महासैन्यम् असुराणां तथाम्बिका ववर्षसायकैः तीक्ष्णी तथा शक्तिपरश्वदैः ततो दुर्धरकोप कृत्वा नादं सुभैरवं प्रपादासुरसेनायां सिंहो देव्या स्ववाहने काञ्चित्करप्रहारेण देस्यानासेन चापरान् आक्रान्तिताधरेणान्यान् स जगान महासुरान् केषाञ्चित् पाटयामास न चैकोष्ठानि केसरी तदा तलप्रहारेण शिरांसि कृतवान् पृथके विच्छिन्नबाहुशिरसः हितास्तेन तदा परे पपौ चरुधिरं गोष्ठाम् अन्येषां तदकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिना देव्या वाहनेनादिगोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं चक्षयितं कृष्णं कालीकेसरिना तथा सुकोपदैत्याधिपतिः शुम्भो प्रस्फुरितादरः आज्ञापयामास जतो चण्डमुण्डो महासुरो हे चण्ड हे मुण्डबलैः बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतान् लघु केशेष्वाकृष्य बद्ध्वा यदि वा संशयो युधि तदा शेषायुधैः सर्वैः असुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहेन विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा त्वामताम्बिकाम्। ओम जय श्रीमार्कण्डेय पुराणे साबर्णिके मन्वन्तरे देवी महात्म्ये षष्ठोऽध्यायः। ओं क्लीं जयन्ती सांगायै सायुधायै शक्तिगायै सबरिवारायै समाहनायै नमस्कार धूम्राक्षै नमस्कारान् समर्पयामि नमः। अथ सप्तमोऽध्यायः चण्डमुण्डवधः। ध्यानं ध्यायेयं रत्नपीठेषु सकलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्ग्रीं सरोजे शशिकलधरां वल्लकीं वादयन्तीं कल्हारां बद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि बालाम्। ओम ऋषिरुवाच आज्ञप्तास्ते ततोदित्यः चण्डमुण्डपुरोगमः चतुरङ्गबलोपेतः युर्रभ्यद्युतायुधाः तदृष्टे सतो देवीम् ईषद्यासां व्यवस्थितां सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तां समुन्मातुम् उद्यमं चक्ररुद्यतः आकृष्टतापसीधारेन् तत्सैन्ये तत्समीपकाः ततः कोपं चकारोच्चैः अभ्युगान्तानरीं प्रति कोपेन चास्यं मदनम् अशिवर्णमभूत् तदा भ्रुकुटीकुटिता तस्य ललाटफलगात्रितं काली करालवदना विषुक्रान्ताशिपाशिनी विचित्रखड्वाङ्गधरा नरमाला विभूषणा द्वीपी चर्मपरिधाना शुष्का मांसातिभैरवा अतिविस्तारवदना जिह्वालनभीषणा निमक्तारक्तनयना नादापूरितदिग्मुखा सा वेगेनाभिपतिता घातयन्ति महासुरान् सैन्ये तत्र सुरारीणाम् अभक्षयति तत्बलं पार्ष्णिग्राहाङ्कुशाग्राः योधघण्टा समन्वितान् समादायैकहस्तेन मुखं शिक्षेप वारणान् तदैव योधं सुरगै रथं सारथिना सह निक्षिप्य वक्त्रे दशनै सर्वमित्यादिभैरवम् एकं जग्राह केशेषु ग्रीवयामथ चापरं पादेनाक्रम्य चैवान्यम् असुराणाम् अपोतयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः बलिनां तत्बलं सर्वम् असुराणां दुरात्मनां ममर्दभक्षयस्तान्यान् ताडयत्
अन्यञ्च ताडयत्तथा आसीनानि हता केचित् खड्वाङ्गताडिता जग्मुर्विनाशमसुरा दन्ताकराभिहतास्तथा क्षणेन तद्बलं सर्वम् असुराणां निपातितं दृष्ट्वा चण्डोऽपि दुद्राव मधुभीषणं सरवर्षे महाभीमैः भीमाभीं तामहासुरः साधयामास चक्रैश्च मुण्डक्षिप्ते सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखं बभुर्यथार्कबिम्बानि सुबहूनि घनोदरं ततो जहास तिरुषा भीमां भैरवनादिनी काली करालवक्रान्त दुर्दर्शा दशनोज्ज्वला उत्थाय च महातिम्मं देवी चण्डमधावते गृहीत्वा चास्य केशेषु शिरश्चेनातिसाञ्चनते अतमुण्डोऽभ्यधावत्वं दृष्ट्वा चण्डं निपातितं तमप्यपाति यद्भूमो सकड्गाभिषतं वृषा ततः शीघ्रं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च संहावीर्यं दिशो भेदे भयादरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाटः स मत्स्रिवेद्यः चण्डिकां मया तवात्रो परगतो चण्डमुण्डो महापशु वृद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तावानीतो ततो दृष्ट्वा चण्डमुण्डो महासुरो उवाच काली कल्यालीं ललिकां चण्डिकां वतः च गृहीत्वा त्वामुपागता चामुण्डेति तथा लोके ख्याता देवी भविष्यति। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये सप्तमोऽध्यायः। ओम क्लीं जयन्ती सांगायै सायुधायै सशक्तिकायै सपरिवारायै सवाहनायै काली चामुण्डा देव्यै कर्पूरबीजाधिष्ठात्रे नमस्कारान् समर्पयामि नमः। अथ अष्टमोऽध्यायः। रक्तबीजवतः ध्यानम् अरुणां करुणां तरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अनिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीम्। ओं ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयिते स्वशुरेश्वरः ततः कोपपराजीनान् तेजा शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशतः अद्य सर्वबले दैत्या षडाशीतिरतायुधाः कम्बोनां च दुरशीतिर्निर्यान्तु सबलैर्वृतः कोटिवीर्याणि 50 असुराणां कुलानि वै 100 कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालकादौर्हृदामोर्वा कालकेयास्तथासुराः युद्धाय सज्जनिर्यान्तो आज्ञाया त्वरिता मम इत्याज्ञाप्याशुरपतिः शुम्भो भैरवशासनः निर्जगाममहासैन्यः सहस्रैर्भुविर्वृतः आयान्तं चण्डिकां दृष्ट्वा तत्सैन्यम् अतिभीषणं जासने पूरयामास धरणी गगनन्तरं तदसिंहो महानाथ मतवा कृतवान् नृप घंटा स्वनेन तन्नाद अंबिकादोपब्रह्मयते धनुर्ध्यासिंह घंटानां नादा पूरिततिमुखा निनादैर्भीषणे काली जिज्ञे विस्तारितानन तन्निनादमुपश्चित्य दैत्यसैन्य चतुर्दशं देवी सिंहस्तथा काली सरोषैः परिवारितः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवायामरसिंहानां भतिवीर्यफलान्विताः ब्रह्मेषु गः विष्णूनां ततेन्द्रस्य च शक्तयः शरीरेभ्यो निष्क्रम्यः तद्रूपै चण्डिकां विदुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्देवहीति शक्ति असुरान्योधमाययो हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्ति ब्रह्माणि सभिधीयते माहेश्वरिवृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्त चन्द्ररेखा विभूषण कौमारिशक्तिहस्ता च मयूरवरवाहन ओदमभ्याजयो दैत्यान् अंबिका गुहरूपिणी तथैव वैष्णवी शक्ति गरुडोपरि संस्थिता शङ्खचक्रगदाशार्ङ्ग खड्गहस्ताभ्युपाजयो यज्ञवाराहमतुलं
रूपं यः बिभ्रतो हरेः शक्तिश्चाप्याययो तत्र वाराहीं बिभ्रतीं तनुं नारसिंहेन्द्रसिंहस्य बिभ्रति सदृशं बभुः प्राप्ता तत्र सदाक्षेप क्षिप्तनक्षत्रसंहितः वज्रहस्ता देवेन्द्री गगनादोपरिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिः ईशानो देवशक्तिभिः अन्या तामसरशीघ्रं मम प्रीत्याह चण्डिकाम् ततो देवशरीरातो निष्क्रान्तासि भीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सदा सदोम्रशरीरा मीशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितो ये चान्ये दानवास्तत्र युद्धाय समुपस्थितौ त्रैलोक्यमिन्द्रो लभतां देवा सन्तो हविर्भुजा योऽयं प्रयाति पातालं यदि वाजिनोच्चित बलाबले पाददचेत् भवन्तो युद्धकाङ्क्षिणः सदा गच्छतु प्रत्यन्तो मिशिवा भीषितेन वा नियुतो दैत्येन तथा देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिन् सदा साख्यातमागता तेऽपि श्रुत्वा वधो देव्या सर्वाख्यातं महासुरः अमर्षपूर्धा जग्मुर् यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे सरशक्तिर्षिवृष्टिभिः ववर्षरुद्धतां तातां सा देवी ममनारयः सा च तां भरितान् बाणान् शूलशक्तिपरश्वतान् चिच्चेदलिलैलुग्र शतशोतसहस्रतः ततः सा चण्डिका कृता शूलेनाभिजगानतम् सस्याकृतस्तथा काली शूलपादविधारितान् खड्वाङ्गपोदितां शारी कुर्वन्ती व्याचरत्तदा कमण्डलुजलाक्षेप हतवीर्यहतोदसी ब्रह्माणि चाकरोत् शत्रून् येन येनास्मधावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जघान कौमारी सदा शक्त्यादिगोपिना ऐन्द्रीकुलशपादेन शतशो दैत्यदानवः पेतुर्विदारिता पृथ्व्यां हृदिरोगप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्राकृतवक्षतः वाराहमूर्त्या नपतं चक्रेण विदारिताः नखैर्विदारिताश्चारी भक्षयन्ति महासुरान् नारसिंही च राजौ नाजापूर्णदिगम्बरा अट्राटहासैरसुरा शिवदूतविदूषिता पेतुः पृथिव्या पतितां संशका तथा तदा इति मादृकणं गृद्धं मर्धयन्तं महासुरं दृष्ट्वा विपायो विविधे नेषु देवारिसैनिकः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणादितान् रोधुमभ्यायो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पततस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युयुधे सगदापानि इन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयते कुलिशेन हतस्याशु बहुषु स्रावशोणितम् समुत्तस्तुस्ततो योधा तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषा जातः तद्वीर्यबलविक्रमाः ते चापि पुरुषः तत्र पुरुषा रक्तसम्भवः समं मात्रभिरुत्रुग्र शस्त्रपातातिभीषणं पुनश्च वज्रपातेन क्षतमस्य शिरो यदा वाह रक्तं पुरुषाः ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरं वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रयोजगव्याप्तं तत्प्रमाणे महासुरैः शक्त्या जघानकौमारी वाराहि जददासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं सदाभिगतया दैत्यः सर्वा एवानहान् पृथक् मातृकोपसमाविष्टः रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिः भुवि पवादयो वै रक्तोऽघ तेनाचन्तसोऽसुरा तैश्चासुरासम्भूतैर् असुरैः सकलं जगते व्याप्तमासीत् यो देव भयाजग्मानमुत्तमम् तान् विषण्णासुरान् दृष्ट्वा चण्डिका प्राहलत्वरा उवाच कालीं चामुण्डे विस्तीर्णं मदनं कुरु मत्स्यस्त्रपातान् सम्भूतान् रक्तबिन्दोन्महासुरान् रक्तबिन्दोपरिचितत्वं वक्त्रेणानेन वेगिना भक्षयन्ति चरारेण तदुत्पन्नान् महासुरान् एवमेष क्षयं वीक्ष्य क्षीणरक्तो गमिष्यति भक्ष्यमाणास्तया चोग्र
असोत्पत्स्यन्ति चापरे इत्युक्ता तां ततो देवीं शूलेनाभिजगानतं मुखेन काली जगृह रक्तबीजस्य शोणितं ततो सावजगानात् गदया तत्र चण्डिकां नचास्य वेदनां चक्रे गदापातोल्किमामपि तस्याः तस्य देहातो बहुस्रावशोणितं यतस्तत्त्वद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्भूतायाश्च रक्तस्वातान् महासुरः तं चकात चामुण्डा पपोतस्य च शोणितं देवी शूलेन वज्रेण बाणे तदभिरुषिभिः जघान रक्तबीजं चं चामुण्डा पीतशोणितं सपपातमही पृष्ठे शस्त्रसङ्गसमाहितः नीरक्तस्तमहीपालः रक्तबीजो महासुरः तदस्ते हर्षमतुलम् अवापुस्तृतृषनृप हते मातृगणस्तस्मिन् ननर्ता सर्वमधोन्ततः ॐ जय जय श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये अष्टमोऽध्यायः ॐ क्लीं जयन्ती साङ्गायै सायुधायै शक्तिकायै सपरिवारायै सवाहनायै रक्ताक्षी अष्टमातृकायै नमस्कारान् समर्पयामि नमः। अथ नवमोऽध्यायः निशुम्भवतः ॐ बन्धूककाञ्चनरिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां नितबाहुदण्डैः बिभ्राणमिन्दुसकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनुषं वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवदाश्रितं भूयेच्छाम्यहं श्रोतो रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चाधिगोपनः ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हते स्वन्येषु दाहवे हन्यमानं महासैन्यं विलोक्यामर्षवहन् अभयावन्निशुम्भोत मुख्यया सुरसेनया तस्याकृतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटा क्रुद्धा हन्तुं देवीमुपाजयो आजगाम महावीर्यः शुम्भोऽपि स्वबले वृतः निहन्तुं तन्निकाकोपान् कृत्वा युद्धं तु मातृभिः ततो युद्धमदीवासि देव्या शुम्भनिशुम्भयोः शरवर्षमदीवोधं मेघयो इव वर्षतोः चिच्छेदांसां सरांताभ्यां चण्डिकासुरशोत्रैः ताडयामास चाङ्गेषु शस्त्रोभिरसुरेषु निशुम्भो निशितं खड्गं चर्मजाताय सुप्रहम् आदाडयन्मूर्निसिंहं देव्या वाहनमुत्तमम् ताडिते वाहने देवी शूरप्रेणासिमुत्तमम् निशुम्भस्याशु चिच्छेद चामचापेष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागतम् कोपात्मातो निशुभूत शूलं चक्रः दानवाः आयातं मुष्टिपातेन देवी तच्चाप्य चूर्णयते आविद्यातगतां सोऽपि चिक्षेपचण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्नाभस्वत्वमागता ततः परशु हस्तान्तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवी बाणोघैः अपाताय भूतले तस्मिन् पतिते भूमो निशुम्भे भीमविक्रमे प्रातर्यतीव संक्रुद्धः प्रययो हन्तुमम्बिकां सरतस्तस्ततात्युच्चैर्गृहीत परमायुधैः बुधैरष्टभिरतुलैः व्याप्याशेषं बभो नभः तमायन्तं समालोक्य देवी शङ्खमवादयते या शब्दं चापि धनुश्च चकारातिवदुस्तहं पूरयामास ककुभो निजकण्ठास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविदायिना तदसिंहो महानादैः तेजोभिमहामदैः पूरयामास गगनं तां दशैव दिशो दिश ततः काली समुत्पद्य गगनं क्ष्मामताडयते कराभ्यां तन्निनादेन प्राश्वानास्ते तिरोहिताः अट्टाटहासमशिवं शिवदूतीचकारः तैः शब्दमसुरस्तेषु शुम्भकोपं परं यजुः दुरात्मां सृष्टदृष्टेति व्याजहाराम्बिका यदा तदा जयेत्याभिहितं देवीराकाशसंस्थितैः शुम्भेरागत्य या शक्तिः मुक्ता ज्वालातिभीषणा आयान्तीवन्निकूटाभा सान्यरस्ता महोल्कया सिंहनादेन शुम्भस्य
व्याप्तलोकत्रयान्तरं निर्घातनस्वनो घोरो हितवानवनीपते शुभमुक्तांशरादेवी शुभस्तत्प्रहितांशरान् चिच्छेदस्वशितैरुग्रे शतशोतसहस्रतः संसाचन्दिकाकृता शूलेनाभिजगानतं सतताभिहिता भूमो मूर्छितो निपपातः ततो निशम्बः सम्प्राप्य चेतनामातकार्मुकः आजगानशरे देवीं कालीं केसरिणां तथा पुनश्च कृत्वा बाहूनाम् अयुतानां तनुदेशः चक्रायुधेन युधिः साधयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गातिनाशिनी चिच्छेदतानि चक्राणि स्वशरैः कायकांसितान् ततो निशुम्भो वेगेन गदमादाय चण्डिकाम् अभ्यधावत वै हन्तुं दैत्यसेना समावृतः तस्यापतत एवाशु कदां चिच्छेद चण्डिका खड्गेन शीतधारेण शतशूलं समाददे शूलहस्तं समायान्तं निशुम्भम् अमरार्धनं हृदि विव्याजशूलेन वेगा विद्येन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्नसृतोपरः महाबलो महावीर्यो तिष्ठेति पुरुषो वदन् तस्यानुष्क्रामतो देवी प्रहस्य स्वनवत्ततः शिरश्चित्तेत खड्गेन ततो सापतद्भुवि ततः गादोग्रं दंष्ट्राक्षुण्ण शिरोद्रान् असुरांसां सदा काली शिवदूती तदा परान् कौमारिषट्निर्भिन्ना केचिर्नेश्वरमहासुराः ब्रह्माणि मन्त्रपोतेन तोये नान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना पेतुस्तदा परे वराहितुण्डघातेन केचिच्चूर्निकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवाकृताः वज्रेण तैन्द्रियहस्ताग्र विमुक्तेन तदा परे केचिद्दिनेशरसरा केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवद्रोतिप्रकाधिपैः ॐ जयदर्शमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये नवमोऽध्यायः ॐ क्लीं जयन्ती साङ्गायै सायुधायै शक्तिकायै सपरिवाराय सवाहनायै भैरव्यै तारादेव्यै नमस्कारान् समर्पयामि नमः। अथ दशमोऽध्यायः शुम्भवदः ॐ उत्तप्त हेमरुचिरां रविचन्द्रवह्नि नेत्रां धनुश्शरयुताङ्कुशपाशशूलं रम्येर्भुजे च सरतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम् ॐ नमश्चण्डिकादि ॐ ऋषिर्वाच नृशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंमिदं हन्यमानं बलं चैव शुम्भकृतो प्रविद्युतः बलावलेपदुष्टे त्वं मा दुर्गे गर्भमामः अन्यासं बलमाश्रित्य युध्यसे यातिमानिनी देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यता दुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तदा देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनो तनो जग्मुः एकैवासितताम्बिका देव्युवाच अहं विभूत्या बहुभिर्यः रूपै यदस्थिता तत्सम्भृतं मयैकैव एव तिष्ठाम्याजस्थिरो भव ऋषिरुवाच ततः प्रववृते युद्धं देव्या शुम्भस्य चो भुजोः पश्यतां सर्वदेवानाम् असुराणां च दारुणां शरवर्षैः शतैः तथाश्रैश्चैव दारुणैः तयो युद्धमभूद्भूय सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शशतो मुमुचे यान्यताम्बिका भवञ्जतानि दैत्येन्द्र दाप्रीतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्रम् ओङ्कारोच्चारणादिभिः
तरशदशते देवीम् आचादाय यशसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदतेषुभिः छिन्ने धनुषि दैत्येन्द्र तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण तामप्यस्य गर्हिषितम् ततः खड्गमुपादाय शतचन्द्रम् च भानुमते अभ्यधावत देवीम् दैत्यानामधिशेषरः तस्यापतत एवाशो खड्गं चिच्छेद चण्डिका धनुर्मुक्तैषतैर्बाणैः शर्मचार्ककरावलम् अश्वांश पातयामास रथं सारथिना सह हताश्वासादित्यः छिन्नधन्वाभिसारथिः जग्राहमुद्गरं घोरम् अम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैशरैः तथापि सोऽभिधामत्ताम् मुष्टिमुद्यानवेगवान् समुष्टिपातयामास हृदये दैत्यपुङ्गवः देव्यास्तं तापि सा देवी तलोरस्येन ताडयते तलप्रहाराभिहतो विभवातमहीतले सैत्यराज सहसा पुनरेव तदोतितः उत्पाद्य प्रगृह्योचै देवीं गगनमास्थितः तत्रापि सा निराधारा यूधे तेन चण्डिका नियुद्धं केतदादित्यः चण्डिका च परस्परं सकतुप्रथमं सिद्धिः मुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पाट्य भ्रामयामास शिक्षेप धरणीतले संक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यानवेगवा अभ्यधावत दुष्टात्मा चण्डिका निधने च या तमायान्तं तदो देवीं सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि सकताशु पपातोर्व्यां देवी शूलाग्रविक्षतः चालयन् सकलां मृत्युं साधिदीपां सपर्वतम् ततः प्रसन्नमखिलम् हते तस्मिन् दुरात्मनि जगत्स्वात्मदीवापि निर्मलं चाभवन्नवः उत्पादमेघा सोल्काये प्रकाशं से समं मर्युः सरितो मार्गवाहिन्या सदा संसत्रपादिते ततो देवगणा सर्वे हर्षनिर्भरमानसः बभुर्निहते तस्मिन् गन्धर्वो दलितां जगुः आवादयन् स देवान्ये नृतस्तांसरोगणाः बहुः पुण्यस्तदावातः सुप्रभो भूर्दिवाकरः जाजुलश्चाग्नयशान्ता शान्ताजिग्गादिताः स्वनाः ॐ जय जय श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये दशमोऽध्यायः ॐ क्लीं जयन्ती साङ्गायै सायुधायै सशक्तिकायै सपरिवारायै सवाहनायै कामेश्वर्यै नमस्कारान् समर्पयामि नमः। अथ एकादशोऽध्यायः देवी स्तुतिः ध्यानम् ॐ बालार्कविद्युतीमिन्दुकिरीटां तुङ्गगजां नयनत्रयुक्तां स्मेरं मुखीं वरदाङ्कुशपाशभीतकरां प्रभजे भुवनेशे ॐ ऋषिरुवाच देव्याः ते तत्र महासुरेन्द्रे सेन्द्रासुरावह्नि पुरोगमां स्तां कात्यायनीं तुष्टवरिष्ठलाभात् विकासिवक्त्राब्ज विकासिता सा देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽभिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जगदस्वमेक महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयेत दाप्यायते कृत्स्नमलङ्गवीर्ये त्वं वैष्णवैशक्तरणन्तवीर्य विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्नाभिमुक्त्येतो विद्या समस्तास्तविदे विभेदा स्त्रियप्रस्ता सकला जगत्सु त्वयैकया पूरितमम्बयेतत् का ते स्तुतिस्तव्यपरा परोक्ते सर्वभूता यदा देवी मुक्तिप्रदायिनी त्वं स्तुता स्तूयते का वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणि नमोस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतो शक्ते नारायणि नमोस्तुते
सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणि नमोऽस्तुते शरणागतदीनाथ परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते हंसयुक्तविमानस्ते ब्रह्माणि रूपधारिणि कौशाम्भक्षरिके देवी नारायणि नमोऽस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते मयूरकुक्कुटवर्ते महाशक्तिधरे नगे कौमारी रूपसंस्थाने नारायणि नमोऽस्तुते शङ्खचक्रगदाशाङ्ग गृहीतपरमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोऽस्तुते गृहीतोऽग्रमहाचक्रे दंष्ट्रोद्धृतवसुन्दरे वाराहरूपिणि शिवे नारायणि नमोऽस्तुते नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते किरीटिमहावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे नारायणि नमोऽस्तुते शिवधूतिस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते दंष्ट्राकरालबदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रिर्महाविद्ये नारायणि नमोऽस्तुते मेधे सरस्वती परे भूपितामसी नियते त्वं प्रसीदेशे नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते पयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तुते एतत्ते वचनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यां कात्यायिनि नमोऽस्तुते ज्वालाकरालम् अत्युग्रम् अशेषासुरसूदनं त्रिशूलं पातु नो भीतिः भद्रकाळि नमोऽस्तुते हिनस्थिते तेजांसि सुनेना पूज्यया जगते सा घण्टा पातु नो भीतिः पापेभ्यो न सुनानिव असुरासृक्पवातार्ग छत्तिकास्ते करोजुनः शुभाय खड्गो भवतु चण्डिके त्वां नताभयम् रोगानशेषानवहं दुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां ह्यार्थयन्तां प्रजान्ति एतत्कृतं यत्कथनं दयाद्या धर्मदृशां देवी महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कन्या विद्याशास्त्रे तु विवेकदीपे स्वाद्येषु वाक्येषु च गात्वदन्या अमत्वकर्तेति महान्धकारे विभ्रामयायेति तदेव विश्वं रक्षांति यत्र पिशाचनागा यत्रारजोदस्यु बलानि यत्र दावानरो तत्र तथाप्ति मध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरि त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवन्ति विश्वासराजे त्वयि भक्तिनम्राः देवी प्रसीद परिपालयनोर्भीते नित्यं यथा सर्वदाधुनैव सद्यः पापानि सर्वजगतं प्रसम्मयाशु उत्पादपागतनिजां समहोपसर्गान् सन्नतानां प्रसीदत्वं देवी विश्वातिहारिणी त्रैलोक्यवासिनां मीड्ये लोकानां वरदाभव वरदाहं सुरगणान् वरं यन्मनसेच्छजा तं वृद्धं प्रयच्छामि जगदामवकारकं दिवौतुः सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं देव्युवाच वैवस्वतेन्दरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्यान् उत्सर्पेते महासुरः नन्दगोपगृहे जाता यशोदागर्भसम्भवा ततस्थो नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तां सुदानवान् भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति ताडिमी कुसुमोपमः ततो मां देवता स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिका
भूयश्च शतवार्षिक्या अनावृष्ट्यामनम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्यन्ति योनिजा। ततः शतेन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजा शताक्षीमिति मां ततः ततोऽहमखिलं लोकान् आत्मदेह समुद्भवैः वरिष्यामि सुराशाखैः आवृष्टे प्राणधारकैः शाकम्भरीति विख्यातं तदा यस्याम्यहं भुवि तत्रैव वदिष्यामि दुर्गामाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति। पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानप्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति। यदा रुणाख्या त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा शङ्खे च षट्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरं भ्रामरीति च मां लोकास् तदा स्तोष्यन्ति सर्वतः इत्थं यदा यथा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्याम्यरिशंशजम्। ॐ जय जय समार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये एकादशोऽध्यायः। ॐ क्लीं जयन्ती साङ्गायै सायुधायै शक्तिकायै सबरिवारायै सवाहनायै लक्ष्मी बीजादुष्टात्रे गरुडवाहिनी नारायणी देवी नमस्कारान् समर्पयामि नमः। अथ द्वादशोऽध्यायः फलस्तुतिः। ॐ विद्युद्दामसमप्रभा मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालकेटविलसस्ताभिरसाते विदां हस्तैश्चक्रगदाशिकेटविजिकां शापं गुणन्दर्जनीं बिभ्राणामनलात्मिकां श्रीधरां दुर्गां त्रिनेत्रां भजे। ॐ देव्युवाच एभिस्तवेषमां नित्यं स्तोष्यसे च समाहितः तस्याहं सकलां बाधां नाशयिष्यामि संशयम् मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तत् पदं शुम्भनिशुम्भजोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोत्रन्ति चैव ये भक्त्या ममाहात्म्यमुत्तमम् अतेषां दुष्कृतं कृञ्चित् दुष्कृतो न चापदः भविष्यति न दारिद्र्यं तदैवाष्टवियोजनं शत्रुभ्यो न भयं तस्य दस्युवो न नारदः नहस्तानतयोगात् कदाचित् सम्भविष्यति तस्या ममैकं माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्य जनं हितते। उपसर्गानशेषांसो महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन्मम यत्रेतत् पाठ्यते संज्ञनीयमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं ममैतच्चरितम् उच्चार्यं श्राव्यमेव च जानता भावि बलिपूतं प्रथाकृतं प्रतीक्ष्यामि अहं प्रीत्य वह्निहोमं तथाकृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैदं माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वबाधाभिर्मुक्तो धनधान्यसुधान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैदं माहात्म्यं तदा चोत्पत्तये शुभः पराक्रमं च युद्धेषु दातये निर्भयपवान् नृपवः संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं त्वं माहात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तदा दुःस्वप्नदर्शने पीडाशु चोग्राशु माहात्म्यं शृणुयान्मम उपसर्गशमं यान्ति ग्रहपीडाश्च दारुणा दुःस्वप्नं जनविर्भुष्टं सुस्वप्नोपजायते बालग्रहाय भूतानां बालानां शान्तिकारकं सङ्घातभेदे च मैत्रीकरणमुत्तमं दुर्वृत्तानामशेषाणां वनहानिकरं परं रक्षोभूतपिशाचानां बाणादेवनाशनं सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम् पशुष्पार्घधूपैश्च गतदीपैः सदोत्तमैः विप्राणां भोजनैर्होमे प्रोक्षणीयैरहर्निशम् अन्ये च विधेर्भोगे प्रदानेर्वत्सरेण या प्रेतिर्निगृह्यते सास्मिन् सङ्कत्सरितेषु ते श्रुतं हरति पापानि तदारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तिनां मम
युद्धेषु च चरितं जन्मे दुष्टदैत्ये निबर्हणं तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिष्टुतयो यासे आशब्रह्मर्षिभिकृताः ब्रह्मणास्तकृतास्तत्तु प्रयच्छन्ति शुभामतिम् अरण्ये प्रान्तरे वापि तावाग्ने परिवारितः दशर्भिवावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्राणजातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञाप्तो वध्योपन्दगतोऽपि वा आघूर्णितो वा तेन स्थितापोतिर्महार्णवे पपत्सु सापि शस्त्रासु सङ्गामे वृषधारणे सर्वा बाधासु घोरासु वेदनाभ्यागतोऽपि वा सर्वं ममैतच्चरितं नरो मुच्यति सङ्कटात् मम प्रभावात् सिंहाद्या तस्यो वैरिणस्तदा दूरदेववलायन्ते स्मरचरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्का स्वाधिकारान्यथा पुरा यज्ञभागाबुधा सर्वे चकतुर्विनिहतारजः दैत्याश्च देव्या निहते शुम्भदेवैरपि युधि जगद्विध्वंसि तस्मिन् मोहोग्रे तुलविक्रमे ऋषुम्भे च महावीर्ये शेषा पातालमायुः एवं भगवती देवी सानित्यापि पुनः पुनः सम्भोज कुरुते भूप जगतः परिपालनं तयेतन्मोक्षिते विश्वं सैव विश्वं प्रसोज्यते तायता च विज्ञानं दुष्टार्थिं प्रयच्छति व्यातं तयेतत्सकलं ब्रह्माण्डमनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी हरि सैव सृष्टिर्भवत्यजा सतिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैव भावे तथा लक्ष्मी विनाशायोपजायते सुता सम्पूजिता पुष्पैकन्दधूपाधिस्तथा तदा दिवित्तं पुत्रां श्रीमतिन्तर्मे तथा शुभम् ॐ जय श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये द्वादशोऽध्यायः ओं क्लीं जयन्ती सांगाजी सायुधाजी शक्तिकाजी सपरिवाराजी सवाहनाजी लक्ष्मी बीजाधिष्ठात्री गरुडवाहिन्यै नारायणि देव्यै नमस्कारान् समर्पयामि नमः अथ त्रयोदशोऽध्यायः वरप्रधानम् ॐ बालार्कमण्डलाभासां चतुर्बाहं त्रिलोचनां पाशाङ्कुशमराभेतिर्धारयन्तीं शिवां भजे ॐ ऋषिर्वाच एतत्ते कथितं भूप देवी माहात्म्यमुत्तमम् एवं प्रभावसा देवी ययेदं धार्यते जगते विद्या तथैव क्रियते भगवद्विष्णुमादया तया त्वमेष वैश्यस्य तथैवान्ये विवेकिनः मोह्यन्ति मोहितास्तेव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीं आराधिता सैमृणां भोग्यस्वर्गापवर्गदा मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरतस्तनराधिपः प्रणिपत्य महाभागं संस्थितव्रतं निर्विण्णोद्यममत्येन राज्यापहरणेन च जगामसद्यस्तपसे स वैश्यो महामुने सन्दर्शनार्थमम्भाय अधिपूलिनसंस्थितः स वैश्यस्तपस्तेऽपि देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने देव्या हित्वा मूर्ध्नि महिमयीम् अर्हणां च कृतस्य पुष्पधूपाग्निदर्पणैः निराहारो यथाहारो तन्मनस्को समाहितो ददतुस्तोपलिप्सेव निगात्रासृगक्षितम् एवं समाराधयतो त्रिभिर्वर्षा यथात्मनोः परिदुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका देव्युवाच यत्प्रार्थ्यते तया भूप त्वया च कुलनन्दन मत्सत्प्राप्यतां सर्वं तदिदुष्टा ददामिवां मार्कण्डेय उवाच ततो विव्रेणृभो राज्यं विर्भ्रंशनि जन्मनि अत्रीवदनिजं राज्यं हतशत्रुबलं बलात् स्वव्यैष्यस्ततो ज्ञानं वव्रेणिर्भिन्नमानसः ममेत्याहमिति प्राज्ञा सङ्गविच्युतिकारकं देव्युवाच स्वल्पैरहोभिर्नृपते सम्राज्यं प्राप्स्यते भवान् हत्वार्भुर्नस्खलितं तवा तत्र भविष्यति मितस्तभूया सम्प्राप्य जन्मदेवादिवस्वतः सावर्णिको नाम मनुः भवान् भुवि भविष्यति वैश्वर्यातया यश्च वरस्मत्तोऽभिवाञ्छितां तं प्रयच्छामि संसिध्ये तव ज्ञानं भविष्यति मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सत्या भक्त्या ताभ्यामभीष्टुता एवं देव्या वरं लब्ध्वा सुरतक्षत्रियर्षभः सूर्या जन्म समासाद्य सावर्णिर्भविता मनुः एवं देव्या वरं लब्ध्वा सुरतक्षत्रियर्षभः सूर्या जन्म समासाद्य सावर्णिर्भविता मनुः
क्लीं ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये त्रयोदशोऽध्यायः। ओम क्लीं जयंती सांगायै सायुधायै सशक्तिकायै सपरिवारायै सवाहनायै महात्रिपुरसुन्दर्यै श्रीविद्यायै नमस्कारान् समर्पयामि नमः।